मातङ्गी शतनामस्तोत्रम्। श्रीभैरव्युवाच भगवच्छ्रोतुमिच्छामि मातङ्ग्याः शतनामकं यद्गुह्यं सर्वतन्त्रेषु केनापि न प्रकाशितं। श्रीभैरव उवाच शृणु देवि प्रवक्ष्यामि रहस्यातिरहस्यकं नाख्येयं यत्र कुत्रापि पठनीयं परात्परं यस्यैकवारपठनात् सर्वे विघ्ना उपद्रवाः नश्यन्ति तत्क्षणात् देवि वह्निनातूलराशिवत् प्रसन्ना जायते देवी मातङ्गी चास्य पाठतः सहस्रनामपठने यत्फलं परिकीर्तितं तत्कोटिगुणितं देवी नामाष्टशतकं शुभम्। अस्य श्रीमातङ्गी शतनामस्तोत्रस्य भगवान् मतङ्गऋषिः अनुष्टुप् छन्दः मातङ्गी देवता मातङ्गी प्रीत्यर्थे जपे विनियोगाः महामत्तमातङ्गिनी सिद्धिरूपा तथा योगिनी भद्रकाली रमा च भवानी भवप्रीतिदा भूतियुक्ता भवाराधिता भूतिसम्पत्करी च धनाधीशमाता धनागारदृष्टिः धनेशार्चिता धीरवापी वराङ्गी प्रकृष्टप्रभारूपिणी कामरूपप्रहृष्टा महाकीर्तिदा कर्णनाली कराली भगा घोररूपा भगाङ्गी भगाह्वा भगप्रीतिदा भीमरूपा भवानी महाकौशिकी कोशपूर्णा किशोरी किशोरप्रियानन्दयीहा महाकारणा कारणा कर्मशीला कपाली प्रसिद्धा महासिद्धकण्डा मकारप्रिया मानरूपा महेशी महोल्लासिनी लास्यलीलालयाङ्गी क्षमा क्षेमशीला क्षपाकारिणी चाक्षयप्रीतिदा भूतियुक्ता भवानी भवाराधिता भूतिसत्यात्मिका च प्रभोद्भासिता भानुभास्वत्करा च धराधीशमाता धरागारदृष्टिः धरेशार्चिता धीवरा धीवराङ्गी प्रकृष्टप्रभारूपिणी प्राणरूप प्रकृष्टस्वरूपा स्वरूपप्रिया च चलत्कुण्डला कामिनी कान्तयुक्ता कपालाचला कालकोद्धारिणी च कदम्बप्रिया कोटरी कोटदेहा क्रमाकीर्तिदा कर्णरूपा च काक्ष्मीः क्षमाङ्गी क्षयप्रेमरूपा क्षपा च क्षयाक्षाक्षया क्षयप्रान्तरा च क्षवत्कामिनी क्षारिणी क्षीरपूर्णा शिवाङ्गी च शाकम्भरी शाकदेहा महाशाकयज्ञाफलप्राशका च शकाह्वा शकाह्वा शकाख्या च शकाक्षान्तरोषासुरोषासुरेखा महाशेषयज्ञोपवीतप्रिया च
जयन्ती जया जागृति योग्यरूपा जयाङ्गा जपध्यानसन्तुष्टसंज्ञा जय प्राणरूपा जय स्वर्णदेहा जय ज्वालिनी यामिनी याम्यरूपा जगन्मातृरूपा जगद्रक्षणा च स्वधावौषडन्ता विलम्बा विलम्बा षडङ्गा महालम्बरूपा सिहस्ता पदाहारिणी हारिणी हारिणी च महामङ्गला मङ्गलप्रेमकीर्तिः निशुम्भच्छिदा शुम्भदर्पत्वहा च तथानन्दबीजादिमुक्तस्वरूपा तथा चण्डमुण्डा पदा मुख्यचण्डा प्रचण्डा प्रचण्डा महाचण्डवेगा चलच्चामरा चामरा चन्द्रकीर्तिः सुचामीकरा चित्रभूषोज्ज्वलाङ्गी सुसङ्गीतगीता च पायादपायात् इति ते कथितं देवी नाम्नामष्टोत्तरं शतं गोप्यञ्च सर्वतन्त्रेषु गोपनीयञ्च सर्वदा एतस्य सतताभ्यासात् साक्षात् देवो महेश्वरः त्रिसन्ध्यं च महाभक्त्या पठनीयं सुकोदयं न तस्य दुष्करं किञ्चित् जायते स्पर्शतः क्षणात् स्वकृतं यत्तदेवाप्तं तस्मादावर्तयेत् सदा सदैव सन्निधौ तस्य देवी वसति सादरम् अयोगायेत वैवाग्रे सुयोगाश्च भवन्ति वै त एव मित्रभूताश्च भवति तत्प्रसादतः विषानिनोपसर्पन्ति व्याधयो न स्पृशन्ति तान् लूता विस्फोटकाः सर्वे शमं यान्ति च तत्क्षणात् जरापलितनिर्मुक्तः कल्पजीवी भवेन्नरः अपि किं बहुनोक्तेन सान्निध्यं फलमाप्नुयात् यावन्मया पुरा प्रोक्तं फलं साहस्रनामकं तत्सर्वं लभते मर्त्यो महामाया प्रसादतः इति श्रीरुद्रयामले मातङ्गीशतनामस्तोत्रं सम्पूर्णम्।